नमस्ते। अद्यतनपञ्चाङ्गं विश्वावसुसंवत्सरः दक्षिणायनं शरदृतुः भाद्रपदमासः कृष्णपक्षः चतुर्दशी तिथि पूर्वफल्गुणी नक्षत्रं शनिवासरः सूक्तिः उद्धरेतात्मनात्मानं one must elevate oneself by one's own mind. अद्यतन कथा देवभक्तः बिहार राज्ये एकस्मिन् क्षेत्रे सुधीरः नाम एकः परमदेवभक्तः वसितवान्। सः प्रतिदिनं भक्त्या देवस्य प्रार्थनां करोति। देव कृपया मह्यम् आरोग्यं ददातु, धनं ददातु इति। सः किञ्चिदपि प्रयत्नं न करोति, कार्यं न करोति। देवः सहायं करिष्यति इति तस्य दृढविश्वासः। एकस्मिन् दिने सः वृषभशकटेन नगरं गच्छति स्म। मण्मार्गः आसीत्। तदा वृष्टिः आरब्धा। अतीव वृष्टिः निरन्तरम् आगतवती। तदा तस्य शकटस्य चक्रं मार्गे अन्तः गतम्। सः उपविश्य देव कृपया सहायं करोतु, अहं तव परमभक्तः किल, कृपया सहायं करोतु इति प्रार्थनां कृतवान्। तदा मार्गे एकः सज्जनः आगतवान्। सुधीरं दृष्ट्वा पृष्टवान्, भो मित्र, किञ्चित् साहाय्यम् आवश्यकं वा इति। तदा सुधीरः उक्तवान्, भवतः साहाय्यं न आवश्यकम्, देवः अस्ति, सः एव सहायं करोति इति। तदा सज्जनः निर्गतवान्। किञ्चित् समयानन्तरम् अन्यः एकः तरुणः आगतवान्। सः अपि तदैव पृष्टवान्, भो मित्र, किञ्चित् साहाय्यम् आवश्यकं वा इति। तदा सुधीरः उक्तवान्, भवतः साहाय्यं न आवश्यकं, देवः अस्ति, सः एव साहाय्यं करोति इति। तत् श्रुत्वा तरुणः अपि निर्गतवान्। इदानीं वृष्टिः अधिकः अभवत्। जलं तस्य कण्ठपर्यन्तम् आगतम्। तदा एकः ऋषिः आगतवान्, पृष्टवान् च, भो मित्र, किञ्चित् साहाय्यम् आवश्यकं वा इति। तदा सुधीरः उक्तवान्, भवतः साहाय्यं न आवश्यकं, देवः अस्ति, सः एव साहाय्यं करोति इति। तदा सः ऋषिः अपि निर्गतवान्। वृष्टिः अधिकः अभवत्। सुधीरः जले मृतवान्। तदा सः स्वर्गं गतवान्। सः देवं पृष्टवान्, देव, अहं भवतः परमभक्तः। यदा मम कष्टः अभवत्, भवान् किञ्चिदपि सहायं न कृतवान्, मां द्रष्टुमपि न आगतवान्, किमर्थम् इति। तदा देवः उक्तवान्, भो सुधीर, अहं त्रिवारम् आगतवान्, पृष्टवान् च, साहाय्यम् आवश्यकं वा, साहाय्यम् आवश्यकं वा इति, परन्तु भवान् न स्वीकृतवान्। यदि भवान् प्रयत्नमेव न करोति चेत् अहं कथं साहाय्यं करोमि। तदा भक्तस्य ज्ञानोदयः अभवत्। यदि वयं प्रयत्नं कुर्मः तर्हि एव देवः साहाय्यं करोति। कथा अवगता वा? प्रश्नाः। परमभक्तस्य नाम किम्? परमभक्तस्य नाम किम्? सः प्रतिदिनं किं प्रार्थनां करोति? सः प्रतिदिनं किं प्रार्थनां करोति? तस्य किं कष्टम् अभवत्? तस्य किं कष्टम् अभवत्? तस्य सहायार्थं के आगतवन्तः? तस्य सहायार्थं के आगतवन्तः? सः किमर्थं साहाय्यं न आवश्यकम् इति उक्तवान्? सः किमर्थं साहाय्यं न आवश्यकम् इति उक्तवान्? सः स्वर्गं गत्वा देवं किं पृष्टवान्? सः स्वर्गं गत्वा देवं किं पृष्टवान्? अन्ते देवः किं वदति? अन्ते देवः किं वदति? कथायाः का नीतिः? कथायाः का नीतिः? धन्यवादः।